श्रीनृसिंहस्तोत्रम् कुन्देन्दुशङ्खवर्णकृतयुगभगवान् पद्मपुष्पप्रदाता त्रेतायाम् काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः शङ्के सम्प्राप्तकाले कलियुगसमये नीलमेघश्च नाभौ प्रद्योतसृष्टिकर्ता परबलमदनः पातु माम् नारसिंहः नासाग्रम् पीनगण्डम् परबलमदनम् बद्धकेयूरहारम् वज्रम् दंष्ट्राकराळम् परिमितगणनः कोटिसूर्याग्नितेजः गाम्भीर्यम् पिङ्गळाक्षम् भ्रुकुटितटमुखम् केशकेशार्धभागम् वन्दे भीमाट्टहासम् त्रिभुवनविजयः पातु माम् नारसिंहः पादद्वन्द्वम् धरित्र्याम् पटुतरविपुलम् मेरुमद्याह्न सेतुम् नाभिम् ब्रह्माण्डसिन्धो हृदयमभिमुखम् भूतविध्वम् सनेतः आहुश्चक्रन्तस्य बाहुं कुलिशनखमुखम् चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्नस्य विद्वत्सुरगणविनुतः पातु माम् नारसिंहः घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षम् चोर्ध्वम् केशम् प्रणयक्षशिमुखं, शशिमुखम् वज्रदंष्ट्राकराळम् द्वाम् त्रिंशद्बाहुयुग्मम् परिखगदाशूलपाशाग्निधारम् वन्दे भीमाट्टहासम् नखगुणविजयः पातु माम् नारसिंहः गोट्कण्ठम् दारुणान्तम् वनवरविटपीडि डिडिम् डोटडिम्भम् डिम्भम् ढिम्भम् डिडिम्बम् दहमपि दहमः झम् प्रझम् प्रैस्तु झम् प्रैः तुल्यस्तुल्यस्तुल्यत्रिघमघमघमाम् कुङ्कुमाम् कुङ्कुमाङ्गम् इत्येवम् नारसिंहम् वहति ककुभतः पातु माम् नारसिंहः भूभृद्भूभृद्भुजङ्गम् मकरकरकरप्रज्वलाज्वालमालम् खर्झन्तम् खर्ज खर्झम् खज खज खजितम् खर्ज खर्जर्जयन्तम् भूभागम् भोगभागम् गगगगहनम् कद्रुमद्धृत्यकण्ठम् स्वच्छम् पुच्छम् सुकच्छम् स्वचितहितकरः पातु माम् नारसिंहः झम् झम् झङ्कारम् जटिमटिजननम् जानुरूपम् जकारम् हं हं सस्वरूपं हयशतकुभम् अट्टहासं विवेशम् वायुवेगम् सुरवरविनुतम् वामनाक्षम् सुरेशम् लम् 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 लालिताक्षम् नखगुणविजयः पातु माम् नारसिंहः यम् दृष्ट्वा नारसिंहम् विकृतनखमुखम् तीक्ष्णदम् श्राकराळम् पिङ्गाक्षम् स्निग्धवर्णम् जितवपुसदृशः कुञ्चिताग्रोग्रतेजाः भीतामी दानवेन्द्राः सुरभयविनुतिः शक्तिनिर्मुक्तहस्तम् नासास्यम् किम् किमेतम् क्षम्बितजनकजः पातु माम् नारसिंहः श्रीवत्साङ्कम् त्रिनेत्रम् शशिधरधवळम् चक्रहस्तम् सुरेशम् वेदाङ्गम् वेदनादम् विनुततनुविदम् वेदरूपम् स्वरूपम् हों होम् होङ्कारकारम् हुतवहननयनम् प्रज्वलाज्ज्वालफालम् क्षं क्षं क्षम् बीजरूपम् नरहरिविनुतः पातु माम् नारसिंहः अहो वीर्यमहो शौर्यम् महाबलपराक्रमम् नारसिंहम् महादेवम् अहो बलमहाबलम् ज्वालाहो बलमालोलः क्रोडकारम् जार्गवम् योगानन्दश्छत्रवट पावनानवमूर्तयः श्रीमन् नृसिंहविभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृ चिकजलाग्निभुजङ्गरोगक्लेशव्ययाय हरये गुरवे नमस्ते इति श्रीनृसिंहस्तोत्रम्